ఆత్మని చేసుకోనమ్మా. శ్రీమన్మహాదేవ్యై నమో నమః. శ్రీ గురుభ్యో నమః. శ్రీ మహాగణాధిపతయే నమో నమః. चतुर्भुजे चंद्रकलापदं शेकुचोन्नते नमस्ते नमस्ते जगदेकमाता श्रीमहागणाधिपतये नमो नमः. ओम देवीं वाचपदनयन्त देवाः स्वामिस्वरूपाः वदन्ति दानो वन्दे नमोर्धन्वानाः देववागस्मानुपार्वैतु अयं मुहूर्तस्तु शुभकर्मण्योत्तरोत्तरमहारः रविरुद्रस्तु गणाधिपतये नमो नमः. जम्या ओं केशवाय स्वाहा. आचमन చేసుకోండి. नारायणाय स्वाहा. ओं माधवाय स्वाहा. ओं केशवाय नमः. ओं नारायणाय नमः. ओं माधवाय नमः. ओं केशवाय नमः. ओं नारायणाय नमः. ओं माधवाय नमः. ओं केशवाय नमः. नारायणाय नमः. माधवाय नमः. ओं गोविन्दाय नमः. विष्णोः मधुसूदनाद्विक्रमा भावना शरीधरा ऋषिकेशवत्नाभा रामोदराय नमः. शङ्करसुना वासुदेवा वृद्धिविना निरुद्धा पुरुषोद्वदो क्षीयनानन्दमहाधनोपेन्द्राः हराय नमः. श्रीकृष्णाय नमः. श्रीकृष्णपरब्रह्मणे नमो नमः. ओं प्राणानायं उत्तिष्ठन्तु भूतविजाते भूमिभारकाः एते जमविरोधेन ब्रह्मा कृत्वारभे. ओं भूर्वं भुवं जनाः. ओं दपावोकुं सत्यं दर्शद्रोहेण्यं भद्रो देवस्य धीमहि धियो यो नः प्रचोदयात्. भूर्भुवस्सुवरो ममानुपातद्वयपरमेश्वरं स्वाभाभ्यां शुभे शोभने मुहूर्ते श्रीमहाविष्णो हराकियः प्रवर्तमानस्याद्य ब्रह्मणार्थे श्वेतराकल्पमैवश्रुतमन्वन्तरे कलियुगे वृद्धोपरम्भोद्वीपे भरतवर्षे भरतखण्डे अस्मिन् वर्तमानव्याभारतान्तरमानाश्री विजयनामसंवत्सरे दक्षिणाय शत्रुः शरद्धरतु आश्वयुजमासे उष्णपक्षे शुक्लपक्षे तृतीयायाम् इन्दुवाचनदुर्फलकृतरभयोगसुवर्णेमं गुणविशेषाधोद्रीमान् परमसुपोत्रोपति श्री विद्यां शान्तमूर्तिं देवी नामति भगवती दुर्गाम्बिका महादेवां सहकुटुम्बानां सभान्तवानां सौख्यानुक्षेमस्थैर्यधैर्यवेरुजभयाजुरारोग्यैश्वर्याभिवृद्ध्यर्थो शरन्नवरात्रिवसे तृतीयदिवसे सायंकालरात्रौ प्रारम्भकाले च श्रीमहादेवी देवताः अन्नपूर्णा स्वरूपिणी त्रिमूर्त्यात्मकरूपिणी महादेवी साम्राज्यलक्ष्मीप्रदाताः महालक्ष्मी महाकाली महालक्ष्मी अनुग्रहता कृपा करुणाक्षित्यर्थं श्री अन्नपूर्णा देवता त्रिमूर्तिरत्न महादेवी सर्वसाधित्यर्थं अन्नपूर्णा देवी आराधनं करिष्ये. అది ఆదియానం పుష్పమో కుంకుమ అంటే పట్టుకుని నమస్కారం చేసుకోండి. ఓం ఐం హ్రీం శ్రీం ఐం ఓం ఆయి ఆనందవల్లి అమృతకరదల్లి ఆదిశక్తి వ్రాయి మాయా మాయా స్వరూపి స్ఫటిక మణిమయీ మాతంగి జడంగి జ్ఞాని జ్ఞానస్వరూపి నదని పరిమళి నాదామోంకారయోగి యోగి యోగానసుంద భువన రసకరీ సౌందర్య ఐం నమస్తే. महादेव्यै भगवे नमः. ध्यायामि ध्यानं समर्पयामि. बाला वन्दे कटाक्षी मम हृदयसखी मुक्ता भावकृदण्डी व्याली यज्ञोपवीते विकटकटीधरी वीरशक्ति प्रदानी बाले बाले मौले सुतकुजपदर्तान्तेऽग्नि काली त्वां करुरूपी खगगगनरुधि कारिणी क्लीं नमस्ते. महादेव्यै नमः. वाहयामि आवाहनोर्पयामि. मल्ली कुंकुम पट्टुकोनि मूलाधारे महिम्नि
कृतवहनयनी मूलमन्त्री त्रिनेत्री आराहकेयूरवल्ली अखिलसुखकरी अम्बिकायै शिवाया वेदान्तरूपी विरुतकनतटी वीरतन्त्री भवानी सौरी संसारयोनि सकलगुणमयी तेभ्यां श्रीं सौः नमस्ते महादेव्यै नमो नमः रत्नसिंहान् समर्पयामि ओम कुंकुमे ह्रीं क्लीं सौः सर्वमन्त्रे मम वरदुभकरी अङ्कराजेतिस्थायिः श्रीं ह्रीं क्लीं बीजमुख्यै दिनकरकिरण्यै ज्योतिरूपे शिवाख्ये ह्रीं ह्रीं ह्रूमेव वर्णे मकरणकिरणः बालवानस्थूले क्षां क्षीं क्षूं कामवासे सकलदेकरी शक्तिवारे नमोऽस्तुते इत्याह महादेव्यै नमः हस्तायुपादयोः पाद्यमर्पयामि मल्लिकुङ्कुमे नमः सर्वमङ्गलमाङ्गल्ये नमः शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते हस्तयोः आर्घ्यं समर्पयामि मधुकैटभविद्रावाविधात्रे वरदे नमः ओम देहि जयं देहि यशो देहि विशो देहि महादेव्यै नमो नमः मुखे आचमनीयं समर्पयामि महिषासुरसंहारि विधात्री वरदे नमः धूम्रलोचन दर्पग्नि विधात्री वरदे नमः इत्याह महादेव्यै नमो नमः सुबोधक स्नानं समर्पयामि रक्तबीजकुलक्षेत्री चण्डमुण्डविवर्धिनी निशुम्भशुम्भमदनी तदधूम्राक्षवर्धिनी महादेव्यै नमो नमः पञ्चामृतस्नानं समर्पयामि वन्दिताग्रयुगे दैर्योभाग्यदायिनी आदित्यरूपचरिते सर्वशत्रुविनाशिनी महादेव्यै नमो नमः नारिकेलमृतस्नानं समर्पयामि नदेभ्यः सर्वदा भक्तचिन्तिके दुरितापहे तद्भक्त्यो भक्तिपूर्वत्वां चण्डिके व्याधिनाशिनी महादेव्यै नमो नमः इति शुद्धोदकस्नानं समर्पयामि देहि सौभाग्यमारोग्यं देहि देहि देवी बलं सुखरूपं विदेहि द्विषदां देहि बलमुज्जगैः महादेव्यै नमो नमः इति गङ्गाजलस्नानं समर्पयामि स्नानान्तु शुद्धाचमनं समर्पयामि कुङ्कुमे नमः सुरासुराशिरोरत्ननिषूधासनाम्बुधे प्रचण्डदैत्यदर्भग्निचण्डिके मृदाभवे महादेव्यै नमो नमः वस्त्रयुग्मं समर्पयामि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं च महाङ्कुरुः चतुर्भुज चतुर्वक्त्रं कृते परमेश्वरी महादेव्यै नमो नमः यज्ञोपवीतं समर्पयामि इन्द्राणीपति सद्भावपूजिते परमेश्वरी देवी प्रचण्डदोर्दण्डदैत्यदर्पविनाशिनी महादेव्यै नमो नमः गन्धान् दारयामि देवी भक्तजनोद्धामा दत्तानन्दोदयान्विते पुत्रं देहि धनं देहि सर्वान् कामान् च देहि मे महादेव्यै नमो नमः इत्याह कुङ्कुमां समर्पयामि मल्लिका सुगन्धनी मालत्यागो मायावदान पूजार्थं प्रतिप्रिये श्रीविद्यां परिपूर्णमेरुशकरे बिन्दुत्रिकोणे स्थितां वागीसादमस्तपूर्णजननीं वन्दे शिवाकारके कामाक्षीं करुणां प्रसान्नमयीं कामेश्वराङ्गस्थितां कान्तां चिन्मया कामकोटिलयां श्रीब्रह्मविद्यां भजे महादेव्यै नमो नमः इत्याह पुष्पान् समर्पयामि पुष्पमालिकां समर्पयामः पुष्पैः पूजयामि ओम ऐं ह्रीं श्रीं कुङ्कुमेष्कुङ्कुमदलाय ओम ऐं ह्रीं श्रीं अन्नपूर्णायै नमः ओम शिवायै नमः ओम देव्यै नमः ओम देवायै नमः ओम पुष्ट्यै नमः ओम सरस्वत्यै नमः ओम सर्वज्ञायै नमः ओम पार्वत्यै नमः ओम दुर्गायै नमः ओम सर्वाण्यै नमः ओम शिववल्लभायै नमः ओम वेदवेद्यायै नमः ओम महाविद्यायै नमः ओम विद्याधात्रे नमः ओम विशारदायै नमः ओम कुमार्यै नमः ओम त्रिपुरायै नमः ओम बालायै नमः ओम लक्ष्म्यै नमः ओम वैहारिण्यै नमः ओम भवान्यै नमः ओम विष्णुजनन्यै नमः ओम ब्रह्मदेवीजनन्यै नमः ओम गणेशजनन्यै नमः ओम शक्त्यै नमः ओम कुमारजनन्यै नमः ओम शुभायै नमः ओम भोगप्रदायै नमः ओम भगवत्यै नमः ओम भक्ताभीष्टप्रदायिन्यै नमः ओम भवरोगहराय नमः ओम भव्याय नमः ओम शुभ्राय नमः ओम भरोमङ्गलाय नमः ओम भवान्यै नमः ओम चञ्चलाय नमः ओम
गौर्यै नमः ॐ चारुचन्द्रकलाधराय नमः ॐ विशालाक्ष्यै नमः ॐ विश्वमाताय नमः ॐ विश्ववन्द्याय नमः ॐ विलासिन्यै नमः ॐ नार्याय नमः ॐ कल्याणलयाय नमः रुद्राय नमः ॐ कमलासनाय नमः शुभप्रदाय नमः शुभाय नमः अनन्ताय नमः मत्तमेमत्तामपि नमयोदयम् अम्बाय नमः संसारदन्ये नमः मुरार्ये नमः सर्वमङ्गलाय नमः विष्णुसंसेविताय नमः सिद्धाय नमः ब्रह्मण्ये नमः सुरसेविताय नमः परमानन्दाय नमः शान्ताय नमः परमानन्दरूपिण्ये नमः परानन्दप्रदाय नमः परोपकारकृताय नमः परमाय नमः भक्तवत्सलाय नमः पूर्णचन्द्राभवदनाय नमः पूर्णचन्द्रनिसुम्भकाय नमः शुभलक्ष्मणसम्पन्नाय नमः शुभानन्दगुणार्णवाय नमः शुभाय नमः सौभाग्यमयाय नमः सुभादाय नमः रतिप्रियाय नमः चण्डिकाय नमः चण्डमदनाय नमः चण्डदर्पनिवारिणे नमः मार्ताण्डनयनाय नमः साध्व्यै नमः चन्द्राग्नयनाय सत्याय नमः पुण्डरीकाराय नमः पूर्णाय नमः पुण्यदाय नमः पुण्यरूपिण्ये नमः मायादिकाय नमः ज्येष्ठमयाय नमः श्रेष्ठधर्मात्मवन्दिताय नमः सृष्टिये नमः सङ्गलैकाय नमः सृष्टिहेतुकपद्धन्ये नमः शान्ताय नमः सूरहस्ताय नमः सिद्धिसंहारकान्ये नमः मन्दस्मिताय नमः स्कन्दमाताय नमः सिद्धचित्ताय नमः शुद्धचित्ताय नमः मुनिसंस्ताय नमः भगवते श्रीदक्षाय नमः दक्षाध्वरविनाशिन्ये नमः सर्वार्थदात्र्यं सावित्र्ये नमः सदाशिवकुटुम्बिन्ये नमः नित्यसुन्दरसर्वाङ्गे नमः श्रीरच्चिदानन्दलक्षणाय नमः श्रीं सर्वदेवतासम्पूज्ये नमः श्रीशङ्करप्रिया वल्लभानुते सर्वाधाराय महादेव्ये नमः अन्नपूर्णायै नमः श्रीकृत्यै नमः श्रीकृत्यै नमः श्रीं विद्यायै नमः श्रीं सर्वपदपुराय नमः श्रीं श्रद्धाय नमः श्रीं विभूतियै नमः श्रीं स्वरूपये नमः श्रीं परमात्मिकाय नमः श्रीं वाच्यै नमः श्रीं मध्वाय नमः श्रीं मध्वाय नमः श्रीं सुजये नमः